ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवन्तोऽष्टूयमानोऽप्यगुणो विभृविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गाथापाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुद्याः पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे तत्र हरतेरनुद्यमने च इत्यत्र शक्तिलाङ्गलाङ्कुशतोमरयष्टिघटघटी धनुःशूरहेरुपसङ्ख्यानम् इति वार्तिकं पठितं। तत्र शक्त्यादिषु उपपदेषु ग्रहधातोः अच प्रत्ययः भवति इति अर्थः दृष्टः। शक्तिग्रहः, लाङ्गलग्रहः इत्यादीनि उदाहरणानि तत्र साधितानि। ततः सूत्रे च धार्ये अर्थे इति वार्तिकमग्रिमं पठितं। तत्र सूत्र उपपदे सते धार्ये अर्थे गम्यमाने ग्रहधातोः अच प्रत्ययः भवति सूत्रग्रहः इति उदाहरणं दृष्टम्। अचि सति सम्प्रसारणाभावः अपि सर्वत्र उदाहरणेषु दृष्ट एव। तत्र उक्तं यस्तु सूत्रं केवलम् उपादत्ते न तु धारयति तत्र अणेव सूत्रग्राहः इति। ततः वयसि च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र वयोर्थे गम्यमाने उद्यमनप्रसङ्गे च गम्यमाने तत्र ह्रिय धातोः अच् प्रत्ययः भवति इति अर्थः वयसि च इत्येतस्य पठितः। ततः प्रकृते मूले एव उक्तम् उद्यमनार्थं सूत्रं कवचहरः कुमारः इति च उदाहरणं तत्र साधितं। तदनन्तरम् आङ्गिताच्छील्य इति पठितम्। आङ् उपसर्गपूर्वकत्वात् हृ धातोः तत्र अच् प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। कर्मणि उपपदे सति यथा गतसूत्रे अपि कर्मणि उपपदे सति कवचहरः कुमारः इति साधितं। तद्वत् प्रकृते पुष्पाहरः इति उदाहरणं साधितम्। अत्र पुष्प इति उपपदे सति आङ् इति उपसर्गपूर्वकत्वात् ह्रियधातोः अचि सति पुष्पाहरः इति साधितं। ताच्छील्यत्वं गम्यमानं स्यात्। ताच्छील्यार्थः यदि नास्ति तर्हि तु कर्मण्यनित्येव भवति। भारं हरति इति भारहारः इति। ततः अर्हः इति उदाहरणम् इति सूत्रं पठितम्। अर्हतेः अच् स्यात् कर्मण्युपपदे इति सूत्रस्य अर्थः दृष्टः। अणोपपादः इति पठितं। पूजार्हा ब्राह्मणी इति उदाहरणं तत्र दृष्टम्। तदनन्तरं स्तम्भकर्णयोरमिजपोः इति सूत्रं पठितं। स्तम्भकर्णयोरुपपदयोः रमि जप इत्यनयोः इति आभ्यां धातुभ्याम् अच् प्रत्ययः भवति। हस्तिसूचकयोः अर्थयोः गम्यमानयोः इति वार्तिकेन उक्तं। हस्तिसूचकयोरिति वक्तव्यम् इति। ततः स्तम्भे रमते स्तम्भे रमो हस्ति तत्पुरुषे कृतिबहुलम् इति हलदन्तात् सप्तम्याः संज्ञायाम् इति वा ङेरलुक् इति उक्तम्। तदनन्तरं करणे जपः सूचकः इति उदाहरणमत्र साधितं। ततः
शमिधातोः संज्ञायाम् इति सूत्रं पठितं। शमि उपपदे सति धातोः अच् प्रत्ययः भवति संज्ञायां गम्यमानायाम् इति अर्थः दृष्टः। शं भवति इति शम्भवः, शं वदति इति संवदः इति पठितम्। अत्र सिद्धान्तः कश्चन पठितः। पुनर्धातुग्रहणं बाधकविषये अपि प्रवृत्त्यर्थम् इत्युक्तम्। ततः नाम क्रियों हेतुताच्छील्यानुलोमेषु इत्यादिना प्राप्तस्यापि बाधकस्यापि अत्र प्रवृत्तिः न भवति। क्रियों हेत्वादिषु टो मा भूत् इत्युक्तं। शङ्करा नाम परिव्राजिका तच्छीला इति तत्र पठितम्। तदनन्तरम् अधिकरणे शेतेः इति अग्रिमं सूत्रं पठितम्। अधिकरणे उपपदे सति शी धातोः अच् प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। खेशेते इति खषयः इति उदाहरणं पठितम्। अत्र वार्तिकं पार्श्वादीषु उपसङ्ख्यानं पार्श्वादिषु उपपदेषु सत्सु शीङ् धातोः अच् प्रत्ययः वक्तव्यः। पार्श्वाभ्यां शेते इति पार्श्वशयः, पृष्ठशयः, उदरेण शेते इति उदरशयः। उत्तानादिषु कर्तृषु इति अग्रिमं वार्तिकं पठितम्। उत्तानः शेते इति उत्तानशयः, अवमूर्धशयः, अवनतो मूर्धा यस्य सः अवमूर्धा अधोमुखः शेते इत्यर्थः इति उदाहरणस्य अर्थोऽपि उक्तः। ततः वार्तिकमत्र पठितं गिरौडश्छन्दसि। गिर्युपपदे तत्र शीङ् धातोः डप् प्रत्ययः भवति, तस्य अर्थः दृष्टः। गिरिशः इति साधितं। लोके तु गिरिशयः इत्येव भवति। एवञ्च गिरिशः इति वेदे एव भवति, तर्हि कथं गिरिशम् उपचचार इत्यादयः प्रयोगाः सिद्ध्यन्ति इति चेत् तत्र उक्तं गिरिः अस्य अस्ति इति विग्रहे लोमादित्वात् शप् प्रत्यये कृते सति गिरिशः इति प्रयोगः लोके अपि साधयितुं शक्यः इत्युक्तम्। ततः चरेष्टः इति सूत्रं पठितम्। अधिकरणे उपपदे चरधातोः टप् प्रत्ययः भवति। कुरुचरः कुरुचरी इति उदाहरणद्वयं तत्र साधितं। तस्य टित्वात् ङि भवति इति चापि दृष्टम्। लोके तत्र ततः परं सूत्रम् अग्रिमं पठितं भिक्षासेनादायेषु च। भिक्षाञ्चरति इति भिक्षाचरः, सेनाचरः। ततः उक्तम् आदायेति ल्यमन्तम् आदायचरः इति। ततः उक्तं कथं प्रेक्ष्य स्थितां सहचरीम् इति पचादिषु चर्डिति पाठात् सिद्ध्यति इति उक्तं तत्र। ततः अस्माभिः पुरोग्रतोग्रेषु सर्तेः इति सूत्रं पठितं। पुरस् इत्यादिषु सूत्रे पठितेषु उपपदेषु सत्सु सृधातोः अच् प्रत्ययः अच् न टप् प्रत्ययः एवं खलु, एवं टप् प्रत्ययः भवति। सूत्रस्य अर्थः पठितः। पुरःसरः, अग्रतःसरः, अग्रम् अग्रे, अग्रेण वा सरति इति अग्रे सरः। सूत्रे अग्रे इति एदन्तत्वमपि निपात्यते इत्युक्तम्। एवं तर्हि यूथं गर्वितकृष्णसारम् इति उदाहरणं कथं सिद्ध्यति, कथं वा सिद्ध्येत् इति तत्र उक्तं चेत् बाहुलकात् भवति इति हरदत्तेन अत्र उच्यते एवं खलु। नाम एत्वा भावः बाहुलकादेव अत्र संसाध्यः इति भावः। तदनन्तरं पूर्वे कर्तरि इति सूत्रं पठितं। पूर्व इति उपपदे सति कर्तृवाचिनि पूर्व उपपदे सति इतोपि तत्र मूले तु इतोपि स्पष्टतया उक्तं पूर्वशब्दे उपपदे सर्तेः टः स्यात्। पूर्वः सरति इति पूर्वसरः। तत्र दलप्रयोजनं दलकृत्यं नाम कर्तरि इति कुतः उच्यते, पूर्वं देशं सरति इति पूर्वसारः, तत्र तु कर्मण्यणेव भवति इति उक्तं। ततः क्रियों हेतुताच्छील्यानुलोमेषु इति
सूत्रमग्रे पठितम्। येषु द्योत्येषु करोतेष्टः स्यात् इति अस्य सूत्रस्य अर्थः दृष्टः। तत्र अतः कृगमि इत्यनेन तत्र जिह्वामूलीयत्वस्य बाधः क्रियते, अतः यशस्करी इति उदाहरणं सिद्धं भवति। विद्या भोगकरी, यशस्करी, सुखकरी इत्यादि श्लोकेषु दृश्यते खलु। यशस्करी इति भवति। यशस्करी विद्या, श्राद्धकरः, वचनकरः, नाम ताच्छील्ये अर्थे श्राद्धकरः आनुलोम्यार्थे च वचनकरः इति उदाहरणम् अस्माभिः दृष्टम्। ततः एवं गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः आसन्। बाहुलकादिति पूर्वे कर्तरिशब्दः कर्तृवाचिनि गौणः तदाह कर्तृवाचिनीति क्रियो हेतुः कारणम् आनुलोम्यम् आराध्यचित्तानुवर्तनं द्योत्येष्विति कर्तुरेव प्रत्ययवाच्यत्वादिभावः। हेत्वादीषु उपपदेष्विति तु नार्थः व्याख्यानात् कर्मण्युपपदेत्यपि द्रष्टव्यम्। कुप्वोः इति जिह्वामूलिमाशङ्क्याः अतः कृगमि हेता उदाहरति यशस्करी विद्येति। विद्या यशो हेतुः। श्राद्धकर इति श्राद्धक्रियाशील इत्यर्थः। वचनकर इति गुर्वादिवचनानुवर्ती इत्यर्थः इति एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः अयम्। अस्मत्क्रमे तत्र अष्टमः पाठः पूर्वकृदन्तप्रकरणस्य गतपाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्यास्य नवमः पाठः आरब्धः भवति। तत्र अग्रे इदानीं सूत्रम् अस्माभिः पठनीयं वर्तते। तत्र व्याख्याता इङ्गितं करोति दिवाविभा। तत्र मूले समग्रं सूत्रं पठामः। दिवाविभा निशाप्रभाभास्कारान्तानन्तादिबहुनान्दिकिन् लिबिलिबि बलिभक्तिकर्तृचित्रक्षेत्रसङ्ख्याजङ्घः बाह्वहर्य तद्धनुरर्षु। सकृत् पुनः पठामि। दिवाविभा निशाप्रभाभास्कारान्तानन्तादिबहुनान्दिकिन् लिबिलिबलिभक्तिकर्तृचित्रक्षेत्रसङ्ख्याजङ्घः बाह्वहर्य तद्धनुरर्षु। तद्धनुरर्षु एवं खलु। दीर्घं सूत्रं। सूत्रे एकमेव पदं भवति। तत्र प्रथमं पदं नाम इदं प्रथमं पदं नाम दिवाविभा इत्यतः आरभ्य तद्धनुरर्षु एतावत्पर्यन्तं सप्तमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। अत्र केषाम् इतरेतरयोगद्वन्द्वः वर्तते तद् व्याख्याता परिगणयन् अस्ति। पश्यन्तु। दिवा विभा निशा प्रभा भास् कार अन्त अनन्त आदि बहु नान्दी किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाहु अहर यद् तद् धनुस् अरुस् एवं खलु। कथयति येषां सप्तविंशतेर्द्वन्द्वात् सप्तमी इति। कति सन्ति एते? 27। दिवाविभा इति सूत्रे 27 शब्दाः आहत्य पठिताः सन्ति। सम्यक्। ततः अग्रे कथयति एष्विति। नाम अत्र इदं स्मर्तव्यं। क्रियोहेतुताच्छील्यानुलोम्येषु इति समग्रमपि अत्र सूत्रम् अनुवर्तते। चरेष्टः इत्यतः ष्टः इत्यनुवर्तते। कर्मण्यण् इत्यतः कर्मणि इत्यनुवर्तते। सुपिस्थः इत्यतः सुपि इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र
लभ्यन्ते। सम्यक्। तत्र व्याख्याता कथयति एष्विति अग्रे कथयति उपपदेष्विति शेषः। मूले उक्तं खलु एषु उपपदेषु नाम एते 27 शब्दाः उपपदभूताः सूत्रे ये पठिताः तेषु उपपदेषु सत्सु तत्र कृ धातोः टप् प्रत्ययः भवति इति उच्यते। एवं खलु। तत्र उदाह्रियते। व्याख्याता किमग्रे उच्यते अहेत्वादिष्वपीति। तत्तु अयं विषयस्तु अग्रे आयास्यति। वयं क्रमशः नैव मूले एव अस्ति। एषु क्रियः टः स्यात् अहेत्वादावपि। व्याख्याता किं कथयन् अस्ति अहेत्वादिष्वपि। मूले किं दृश्यते अहेत्वादावपि इति अस्ति। अतः व्याख्यातुः पुरतः कदाचित् कौमुद्याः भिन्नः पाठः स्यात् तत्र अहेत्वादिष्वपि इति उक्तं स्यात्। परन्तु अस्माकं पुरतः तु ग्रन्थेषु अहेत्वादावपि इति दृश्यमानं वर्तते। सम्यक्। क्रियो हेतुताच्छील्यानुलोम्येषु इत्युक्तं नाम एषु अर्थेषु कर्मण्युपपदे सति। एवं खलु। धातो नाम कृ धातोः टप् प्रत्ययः भवति इति गतसूत्रे पठितं खलु। तर्हि प्रकृते हेतुताच्छील्यानुलोम्यादयः अर्थाः न सन्ति चेदपि यतः ते एव अर्थाः यदि स्युः तर्हि तु गतसूत्रेण एव टप् प्रत्ययः सिद्ध्यति स्म खलु। एवं खलु। व्याख्याता कथयति हेतुताच्छील्यानुलोम्येषु अगम्येष्वपि इत्यर्थः। हेत्वादिग्रहणस्य अननुवृत्तेरिति भावः। तथा वा हेत्वादिग्रहणस्य अननुवृत्तेरिति भावः नाम तस्य अत्र अनुवृत्तं नास्ति। परन्तु सत्यम् इति वक्तुं शक्यते। तस्य अनुवृत्त्या अत्र किं कर्तव्यं। तत्र प्रकृते नाम वस्तुतः गतसूत्रेण तु सामान्येन उक्तम् एतेषु द्योतेषु करोतेः टः स्यात् इत्युक्तं वा न वा। तत्र कर्मण्युपपदमेव भवतु इत्यपि वस्तुतः साक्षात् नोक्तं। प्रकृते अपि वस्तुतः साक्षात् अर्थकरणसमये नोक्तम् एषु क्रियः टः स्यात् हेत्वादौ अपि अहेत्वादावपि। तर्हि अपि न कस्य ग्रहणं स्यात्। अपि न नाम हेत्वादावपि अहेत्वादावपि इति भावः वा न वा। तर्हि वस्तुतः अहेत्वादावपि इत्युच्यते खलु प्रकृते। तर्हि अपि ग्रहणसामर्थ्यात् हेत्वादावपि भवत्येव। तर्हि हेत्वादिष्वपि हेत्वादौ अपि नाम गतसूत्रे हेत्वादयः पठिताः हेत्वादावपि तत्र क्रियः टप् प्रत्ययः भवति इति यदुक्तं तत्र केषाञ्चन उपपदानां ग्रहणं न कृतं वर्तते। उपपदं तत्र यत्किमपि भवितुमर्हति वा न वा। यशस्करी इत्यत्र यशस् इति उपपदं स्वीकृतं। श्राद्धकरः इत्यत्र श्राद्धम् इति उपपदं स्वीकृतं। वचनकरः इत्यत्र वचनम् इति उपपदं स्वीकृतं। तेषां तु तत्र ग्रहणं नास्ति। परन्तु प्रकृते उपपदानां ग्रहणं वर्तते। अतः एषु उपपदेषु हेत्वादिष्वपि भवेत् अपि च अहेत्वादिष्वपि भवेत्। कः कृ धातोः टप् प्रत्ययः इति भावः। एवं खलु। इति भावः। यथा अपि इति उक्तवान् खलु स्याद् हेत्वादौ अपि इति। तर्हि अपि न पक्षे कः ग्राह्यः। अपि न
ग्रहणं कस्य कर्तव्यं नाम हेत्वादावपि भवति, परन्तु हेत्वादिषु तु गतसूत्रेणैव सिद्धिः, हेत्वादिष्वपि भवति इति एतेन। तर्हि एतेषु उपपदेषु अथवा एतानि उपपदानि विहाय अन्येषु उपपदेषु चेत् हेत्वादावेव क्रियः टप् प्रत्ययः इति अत्र मया अनुभूयमानमस्ति। विशेषः कश्चन अग्रे स्यात् इति व्याख्याता अथवा ग्रन्थकारः कथयिष्यति एव। अस्तु, अग्रे कथ्यते एतेन अहेत्वाद्यर्थमिदं सूत्रमुक्तं भवति। अस्तु, तत्तु स्पष्टं। कथयति अत्र कर्मणि इति सुपि इति चानुवृत्तं यथा योगम् अन्वेति, नाम यत्र यत्र कर्मणः सुपि इत्येतस्य च योगः अथवा शक्यता वर्तते तत्र तयोः तत्तद् उदाहरणसन्दर्भे अन्वयः अथवा सम्बन्धः भवति इति भावः। सम्यक् इति सूत्रार्थचर्चा। अधिकाः विषयः स्फुटतरः तु उदाहरणेषु भविष्यति। सम्यक्। इदानीम् अग्रे दिवाकरः, तत्र कथयति व्याख्याता दिवा इति दिवेत्यकारान्तम् अव्ययम् अह्नीत्यर्थे। तथा नास्ति खलु, दिवि इति अकारान्तं नास्ति खलु, दिवि इति तु आकारान्तं वर्तते, वा न वा? अतः व्याख्यायां दिवेत्याकारान्तमिति वक्तव्यं, वस्तु दिवेत्यकारान्तमिति जातं वर्तते। अथवा तपरकरणं नास्ति व्याख्यातुः पङ्क्तौ इति कृत्वा अकारेण आकारोऽपि ग्राह्यः, परन्तु तत्तु शास्त्रस्य विषयः भवति। व्याख्यातुः पङ्क्तिः शास्त्रं नास्ति खलु, शास्त्रे ग्रहणकशास्त्रं प्रवर्तते। व्याख्यातुः पङ्क्तिः तु ग्रहणकशास्त्रेण सम्बद्धः नास्ति खलु। अतः वस्तुतः व्याख्यात्रा इत्थमेव वक्तव्यं, किं दिवेत्याकारान्तम् अव्ययम् अह्नीत्यर्थे इत्येव वस्तुतः शास्त्रकृता तत्र वक्तव्यम्। ततः कथयति तस्य अधिकरणशक्तिप्रधानस्यापि कः दिवा इति अधिकरणशक्तिप्रधानः भवति, प्रधानम् अव्ययं भवति। वृत्तिविषये कर्मत्वं बोध्यं, नाम वृत्तिविषये प्रकृते समासवृत्तिः वर्तते खलु, उपपदसमासः वर्तते, पुनः कृद्वृत्तिरपि वर्तते। वस्तुतः प्राधान्येन कृद्वृत्तिरेव अत्र वर्तते। कर्मत्वं बोध्यं दिवा अहनि अर्थात्, दिवा अर्थात् अहनि अर्थात् प्राणिनः चेष्टायुक्तान् करोति वा इति विग्रहः। दिवा करोति, दिवा प्राणिनः चेष्टायुक्तान् करोति इति अर्थः अत्र ज्ञातः भवति। वस्तुतः दिवा करोति इति प्रकृते विग्रहः कर्तव्यः। दिवा इत्यस्य अर्थः कः? अहनि इति अर्थः। यथा अधिकरणशक्तिप्रधानम् इदं वर्तते। वृत्तिविषये तु कर्मत्वम् अस्ति, वृत्तिविषये एव कर्मत्वं, वस्तुतः अर्थस्तु तत्र अधिकरणार्थ एव इति विशेषः अत्रत्यः, एवं खलु। अतः दिवा प्राणिनः चेष्टायुक्तान् करोति। यतः यदा रात्रिः भवति सर्वेपि प्राणिनः प्रायशः चेष्टारहिताः भवन्ति, शेरते उलूकान् द्वित्रान् विहाय, अन्ये तु शेरते, तदा चेष्टा न भवति। अतः दिवा करोति, नाम दिवा इति उपपदे सति कृ धातोः टप् प्रत्ययः धातोः गुणः सार्वधातुकार्धातुकयोः इत्यनेन दिवा कर् अ ततः विभक्तिकार्ये कृते दिवाकरः इति उदाहरणं तत्र सिद्धं भवति। अग्रे एवमेव विभाकर इत्यत्र कथयति व्याख्या विभाकरः विभां करोति इत्यर्थः, एवं खलु। विभा नाम प्रभाविशेषः, प्रभा इत्येतस्यैव नामान्तरं विभा इति भवति, प्रकाशः। तां करोति इति विभाकरः। निशाकरः
निशाङ्करोति इति विग्रहः किमपि नास्ति सर्वत्र प्रक्रिया समाना व्याख्याता अग्रे गच्छति एवं प्रभाकरः अग्रे गच्छति भासः करोति इति विग्रहे अतः कृगमि इत्यत्र अतः इति तपरकरणत्वात् सत्त्वस्य अप्रवृत्तेः कुप्वोः इति जिह्वामूलीयविसर्गौ आशङ्क्याः कस्कादिष्विति मूले उक्तम् कस्कादित्वात् सः भास्करः वस्तुतः भासः करोति इति न वक्तव्यम् अथवा बहुवचनं प्रयुक्तं स्यात् वा भाः करोति इति वक्तव्यं वस्तुतः भासं करोति इति वक्तव्यं वस्तुतः वा न वा तत्र अत्र वस्तुतः मूलतः शब्दः तु भास् इति सकारान्तः भवेत् खलु यतः प्रकृते तत्र सूत्रे पठितं दिवाप्रभा भास्कारान्त इति यदि आकारान्तः अयं शब्दः स्यात् तर्हि दिवाप्रभा भाकारान्तः इत्येवं रीत्या सूत्रे पठ्यते स्म परन्तु तथा सूत्रे न दृश्यते खलु सूत्रे तु भास् इति दृश्यते अतः प्रकृते भा इति नास्ति भास् इत्येव अस्ति तथा चेत् एते प्रसङ्गाः युज्यन्ते वा के भासः करोति इति विग्रहे अतः कृगमि इत्यत्र अतः इति तवरकरणत्वात् सत्त्वस्य अप्राप्तेः कुप्वोः इति जिह्वामूलीयविसर्गौ आशङ्क्याः सम्यगेव अस्ति यतः भास् इति शब्दस्य यः सकारः अस्ति खलु वा न वा तस्य सकारस्य ऋत्वात् विसर्गः भवति तत्र अतः कृगमि इत्यत्र तु तपरकरणं कृतं वर्तते अतः तपरकरणत्वात् अस्य विसर्गस्य पुनः सत्त्वं प्राप्तं न भवति अतः जिह्वामूली कुपोः कपौ च इत्यनेन जिह्वामूलीयत्वं स्यात् तथा चेत् भाःकरः इति स्यात् परन्तु तथापि न भवति कस्कादित्वादिति कस्कादिषु च इति कस्कादिगणपाठसामर्थ्यात् प्रकृते विसर्गस्य सकारः एव भवति भास् इति सकारान्तस्य शब्दस्य यः सकारस्य विसर्गः तस्य स्थाने सकारः एव भवति भास्करः इति रूपं सिद्धं भवति इति भावः सम्यक् अतः वस्तुतः भासः करोति इति बहुवचने व्याख्यायां यदुक्तं तदपि युज्यते एव भासं करोति इति एकवचने अपि युज्यते एव यतः भासौ भासः एवं रीत्या रूपाणि स्युः मूलशब्दस्तु भास् इति सकारान्तः अत्र बोध्यः अवगन्तव्यः समीचीनम् ततः अग्रिमं शब्दं यदि पश्यामः दिवाविवः प्रभः भास् ततः कार इति अस्ति तत्र कारविषये व्याख्याता किमपि कथयन्नस्ति वा कारकरः इति उदाहरणमेव कथयन्नस्ति तावदेव तर्हि कथं विग्रहः कारं करोति इति कारकरः कारः नाम कार्यं कार्यार्थे कारशब्दः प्रयुज्यते तर्हि कारं करोति इति कारकरः एवं खलु पूर्वदेव कार इति उपपदे सति कृधातोः टप् प्रत्यये कार गुणादिकं कृत्वा कारकरः इति उदाहरणं सिद्धं भवति समीचीनम् अग्रे अन्तकरः कारान्त अन्त इति अस्ति खलु अन्तं करोति अन्तकरः अग्रे आदिशब्दः अस्ति आदिं कारान्ता कारान्त अन्तशब्दानन्तरम् अनन्तशब्दोऽपि अस्ति खलु आदि अनन्तरमस्ति अतः व्याख्यात्रा अनन्तशब्दः त्यक्तः अनन्तं करोति इति अनन्तकरः अग्रे आदिशब्दः अस्ति आदिं करोति इति आदिकरः तदनन्तरं बहुशब्दः अस्ति
बहुं करोति अथवा बहु करोति इति नपुंसकलिङ्गे अपि शक्यते। बहुं करोति इति बहुकरः। सम्यक्। ततः बहु शब्दसमनन्तरं तद् व्याख्याता कथयन्नस्ति आदिकरः इति सिद्धवत्कृत्याः बहुकर इति अग्रे ननु सङ्ख्याग्रहणेन एव सिद्धे व्याख्यातारं पश्यन्तु एवं खलु सङ्ख्याग्रहणेन एव सिद्धे बहुग्रहणं व्यर्थम् इत्यत आह सङ्ख्या इत्यस्ति खलु सूत्रे एव अत्र सूत्रे एव सङ्ख्या इति पठितं वर्तते खलु अतः सङ्ख्या बहु इत्येतस्य सङ्ख्या इति नाम अस्ति एव केन उच्यते बहुगणवतुडति सङ्ख्या इत्यनेन खलु उच्यते अतः तदेव कथयति ननु सङ्ख्याग्रहणेन एव सिद्धे पुनः नैव सिद्धे बहुग्रहणं व्यर्थमित्यतः बहुशब्दस्य इति मूले द्रष्टव्यं बहुशब्दस्य वैपुल्यार्थं सङ्ख्यापेक्षया पृथग्ग्रहणं नाम अत्र सङ्ख्यावाचकः बहुशब्दः न प्रयुक्तः वैपुल्यार्थः प्रयुक्तः वर्तते विपुलार्थे अपि बहुशब्दः प्रयुज्यते तादृशः अयमत्र शब्दः प्रयुक्तः वर्तते इति भावः ततः अग्रे कथयति वैपुल्यवाचिनस्तस्य न सङ्ख्याशब्दत्वमिति बहुगणवतुडति सङ्ख्या इत्यत्र उक्तं तत्र पूर्वमेव स्पष्टीकृतमिति भावः सम्यक् बहुशब्दानन्तरं नान्दीशब्दः अस्ति तत्र नान्दीं करोति एवं खलु नान्दीकरः इति नान्दी इति शब्दः ईकारान्तः स्त्रीलिङ्गे तत्र मङ्गलकार्यविशेषवाचकः मङ्गलारम्भविशेषवाचकः अतः नान्दीकरः अग्रे सूत्रे शब्दः दृश्यते किं शब्दः तस्य व्याख्याता उदाहरणमस्ति किङ्करः किं करोति इति किङ्करः एवं खलु कथयति इति सिद्धवत्कृत्याः लिपिशब्दस्येति मूले किमुक्तवान् लिपिशब्दौ पर्यायौ स्तः कथयति तथा च लिपिकरः क्षेत्रकरः इत्यन्तं सिद्धवत्कृत्याः अस्तु तर्हि लिपिं करोति इति लिपिकरः लिबिं करोति इति लिपिकरः नाम पकारबकारयोरेव भेदः अर्थस्तु समानः वर्तते इति कथयति ततः साक्षात् सङ्ख्यां प्रति गतवान् व्याख्याता परन्तु अन्येपि शब्दाः सन्ति सूत्रे लिबि शब्दानन्तरं बलिशब्दः अस्ति बलिं करोति इति बलिकरः तदनन्तरं भक्तिशब्दः अस्ति भक्तिं करोति इति भक्तिकरः अनन्तरं कर्तृशब्दः अस्ति कर्तारं करोति इति कर्तृकरः ततः चित्रशब्दः अस्ति चित्रं करोति इति चित्रकरः ततः क्षेत्रशब्दः अस्ति क्षेत्रं करोति इति क्षेत्रकरः तदनन्तरं सङ्ख्याशब्दविषये कथयति व्याख्याता कथयति सङ्ख्येति उदाह्रियते इति शेषः मूले उदाहरणं द्रष्टव्यम् एकं करोति इति एककरः द्वौ अथवा द्वे नाम भिन्नभिन्नलिङ्गे वक्तुं शक्यते द्वौ करोति इति द्विकरः अग्रे च कथयति कस्कादित्वात् अहस्करः एतत् अहन् इति शब्दविषये उच्यमानं वर्तते सङ्ख्याशब्दानन्तरं वस्तुतः कः शब्दः अस्ति तद्व्याख्याता अपि कथयन्नस्ति जङ्घाकरः नाम जङ्घां करोति इति जङ्घाकरः सम्यक् जङ्घः शब्दानन्तरं कः शब्दः अस्ति आम् तत्र बाहु इति शब्दः वर्तते अतः बाहुं करोति इति बाहुकरः व्याख्याता अपि कथयति बाहुकर इति सिद्धवत्कृत्या
अहस्कर नाम अहन् शब्दविषये एव साक्षात् कथयन् अस्ति, परन्तु बाहु सत्यं शब्दानन्तरम् अहन् शब्दः एव वर्तते सूत्रे। बाहु अहन् यत् तद् बाह्वर्यत्तद् इति उक्तं खलु, इति बहवः। तर्हि अहः करोति इति अहस्करः इति भवति उदाहरणं, परन्तु तत्र सत्वं कथं, तत्र नकारः यः वर्तते तस्य नकारस्य स्थाने तु रोसुप् इत्यनेन रेफादेशः भवति। अहङ्कर इत्यवस्थायां रेफादेशे सति अहर्कर एवं खलु, तस्य रेफस्य विसर्गः अहः करः, तदनन्तरं कस्कादित्वात् अहस्करः इति मूले कथयन् अस्ति खलु, कस्कादित्वात् अहस्करः इति प्रयोगः सिद्धः भवति। सम्यक्। कस्कादिषु पाठसामर्थ्यात् प्रकृते सत्वं भवति इति भावः। अग्रे धनुष्कर इति एतद्विषये कथयति। अहन् इति शब्दानन्तरं वस्तुतः धनुष् इति नास्ति, यत् अपि च तद् इति शब्दः भवति। व्याख्याता किं कथयन् अस्ति पश्यामः। अहस्करशब्दे कुप्पोः इति जिह्वामूलीयविसर्गावाशङ्क्याः कस्कादित्वादिति इति अस्ति। अग्रे कथयति नै जहातेः उत्पन्ने, नै उपपदे सति अथवा नै पूर्वपदे सति ओहाक्त्यागे इति धातोः अहन् शब्दः सिद्धः भवति। उत्पन्ने अहन् शब्दे हन् शब्दस्य उत्तरपदतया तद्विसर्गस्य उत्तरपदस्थत्वात् अतः कृगमि इत्यस्य न प्राप्तिः इति भावः। अतः कस्कादित्वादेव प्रकृते षत्वं वक्तव्यम् इति भावः। एवं खलु। अग्रे धनुष इति शब्दः दृश्यते। तत्र व्याख्याता कथयति धनुष्करशब्दे आह नित्यं समास इति। मूले अस्ति खलु नित्यं समासे अनुत्तरपदस्थस्य इति षत्वं धनुः करोति इति धनुष्करः इत्येतस्मिन् विषये इदम् उच्यमानं वर्तते। सम्यक्। तर्हि धनुः करः, धनुः कर विसर्गस्य सत्वं तस्य च षत्वम्, अथवा सत्यं सत्यं नित्यं समासेनुत्तरपदस्थस्य इत्यनेन षत्वं भवति। तत्र इज़ोर् विसर्गस्य अनुत्तरपदस्थस्य नित्यंशः स्यात् कुप्पोः परयोः इति अर्थः अस्य सूत्रस्य सन्धिप्रपञ्चने पठितः खलु। अतः षत्वं भवति। धनुष्करः धनुः करोति इति धनुष्करः इति रूपं सिद्धं भवति। ततः अन्तिमशब्दः भवति अरुष् इति। तर्हि नपुंसकलिङ्गे भवति अरुः करोति इति अरुष्करः इति भवति। तद्विषये किमपि मूले उच्यमानमस्ति। अरुष्करः इत्येव वर्तते। एवं खलु। अत्र व्याख्याता अरुष्करः इति शब्दविषये अपि किमपि कथयन् अस्ति वा इति पश्यामः। कथयति धनुष्करशब्दे आह नित्यं समासे इति प्रत्ययावयवत्वात् इदुत्पदस्य च इत्यस्य न प्राप्तिरिति भावः। अस्तु। धनुष्करः इत्यत्रापि एवमेव, यथा क्षन्तव्यः अरुष्करः इत्यत्रापि नित्यं समासेनुत्तरपदस्थस्य इत्यनेन षत्वे सति अरुष्करः इति प्रयोगः सिद्धः भवति इति एतावान् विशेषः सूत्रस्य उदाहरणेषु भवति। उदाहरणानि अत्र अस्माभिः दृष्टानि। ततः इदानीम् अग्रे पश्यामः कः विशेषः उच्यमानः अस्ति। आम्, व्याख्याता कथयति क्रियोज् विधानमिति।
तत्र मूले वार्तिकं दृश्यते किं यत् तद् बहुषु क्रियोजविधानम् इति। आम्, तत्र किङ्कर इति शब्दः पठितः खलु पूर्वं। दिवाविवाह इत्यादिषु किं शब्दः आगतः। यत् शब्दस्य उदाहरणानि न दृष्टानि सन्ति, तच्छब्दस्यापि उदाहरणानि न दृष्टानि सन्ति। बहुशब्दस्य बहुकरः इति उदाहरणं दृष्टं, परन्तु तत्र अयं विशेषः उच्यमानः अस्ति। किङ्कर किं यत् तद् बहुषु, नाम किं यत् यद् तद्, एते त्रयः न, चतुर्थः बहु इत्यपि वर्तते, बहु इति च एवं खलु। एषु उपपदेषु सत्सु तत्र उच्यते, नाम क्रियः अच् विधानं, नाम अत्र टप् प्रत्ययः मा भवतु, अच् प्रत्ययः भवतु इति कथयति। इति वार्तिकम् उदाह्रियते। किङ्करा व्याख्याता कथयति टस्यापवादः, नाम टप् प्रत्ययस्य अयम् अपवादो भवति इति कथयति। एवं किल। ततः कथयति किङ्करेति उदाह्रियते। किङ्करा कथयति टप् प्रत्यये तु टित्वात् ङीप् स्यादिति भावः, नाम किङ्करी इति स्यादिति भावः। यत्करा तत्करा व्याख्याता कथयति अग्रे हेत्वादिषु पूर्वविप्रतिषेधमाश्रित्य क्रियो हेतु इति किङ्करादिषु ट एव किङ्करी इति न्यासमतं दूषयितुमाह हेत्वादाविति। अस्तु, तां पङ्क्तिं पठामः, परन्तु ततः पूर्वं यत्करा तत्करा नाम यं करोति तं करोति इत्येतस्मिन् अर्थे, अथवा यद् करोति तद् करोति इत्येतस्मिन् अर्थे वा क्री धातोः अत्र टप् प्रत्ययः अच् प्रत्ययः एव एतेन वार्तिकेन भवति। अतः प्रकृते निमित्ताभावात् स्त्रियां ङीप् प्रत्ययः न भवति, अपि तु टप् प्रत्ययः एव नैव अच् प्रत्ययः एव भवति। अतः अदन्तलक्षणं टापमाश्रित्य तत्र तत्र किङ्करा यत्करा तत्करा इत्यादीनि एव उदाहरणानि भवन्ति, अन्यथा यत्करी तत्करी इत्यादीनि अनिष्टानि रूपाणि भवन्ति स्म इति भावः। सम्यक्। आम्, तत्र व्याख्यात्र अवतरणिका उपनिबद्धा खलु, नाम हेत्वादिषु पूर्वविप्रतिषेधम् आश्रित्य क्रियो हेतु आच्छिल्यानुलोमेषु इति किङ्करादिषु ट एव किङ्करीति न्यासकारमतं दूषयितुमाह हेत्वादाविति मूले उक्तं खलु। हेत्वादौ टं बाधित्वा परत्वात् अच्, एवं खलु। पुंयोगे ङीष्, आं पुंयोगे ङीष् भवितुम् अर्हति। व्याख्याता कथयति पूर्वविप्रतिषेधाश्रयणस्य निर्मूलत्वादिभावः, नाम पूर्वविप्रतिषेधाश्रयः भाष्यसम्मतः नास्ति इति, तत्र मूलं किमपि नास्ति इति भावः। कथयति तर्हि किङ्करी इति कथमित्यत आह पुंयोगे ङीष् इति, नाम पुंयोगादाख्यायाम् इत्यनेन पुंयोगे किङ्करी इति रूपमपि प्रकारान्तरेण साधयितुं शक्यते, तदर्थं तत्र क्लेशो नास्ति इति अत्र उक्तम्। इति एतावान् विशेषः दिवाविभेति सूत्रगतः अत्र अवगन्तव्यः। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रमस्ति कर्मणि भृतौ इति। कर्मणि इति सप्तमी विभक्तेः एकवचनान्तं भवति। भृतौ इति अपि सप्तमी विभक्तेः एकवचनान्तमेव भवति। तत्र चरेष्टः इत्यतः ष्टः, कर्मण्यण् इत्यतः कर्मणि, सुपिस्थः इत्यतः सुपि, धातोः प्रत्ययः परश्च इति च अनुवर्तते। सम्यक्। व्याख्याता कथयति कर्मणि इति अनुवृत्तौ पुनः कर्मग्रहणं तु कर्म शब्दस्वरूपग्रहणार्थम्, एवं खलु। कर्मन् शब्दस्य स्वरूपम् अत्र गृह्यते, तदर्थं प्रकृते कर्मन् इत्येतस्य ग्रहणं कृतं वर्तते इति भावः। समीचीनम्। अतः अत्र कर्तुरीप्सिततमं कर्म
इत्यत्र यत् कर्म उक्तं तत् कर्म तु इदं न इति अस्माभिः अवगन्तव्यम्। आम्, कर्मणि इति पदस्य यदनुवर्तनमत्र जातं कर्मण्यण इत्यतः, तस्य तु भिन्नं प्रयोजनम् अत्र भवति। अस्तु, तर्हि कः अर्थः मूले द्रष्टव्यं। कर्म शब्दे उपपदे करोतेः टः स्यात् भृतौ इति। सम्यक्। अतः कर्म करोति इति कर्मकरः, कर्मकरः भृतकः, व्याख्याता कथयति कर्मकरो भृतकः, वेतनं गृहीत्वा यः परार्थं कर्म करोति सः भृतक इत्युच्यते, एवं खलु इति अत्रत्यः विशेषः। कर्मन् इति उपपदे कृधातोः टप् प्रत्ययः नलोपः प्रातिपदिकान्तस्य इति सर्वं द्रष्टव्यं। स्त्रियां तु कर्मकरी इति भवति। कर्मकारोऽन्यः इति। तत्र यत्र भृत्यर्थः गम्यमानः न भवति, नाम भृत्यर्थं कर्म न करोति परन्तु स्वस्मै वा कर्म करोति, अथवा भृत्यर्थे अगम्यमाने कर्म जायमानं यदा भवति केनचन, तर्हि तदा वदामः अयं कर्म करोति, अतः अयं कर्मकारः भवति। अत्र कर्मण्यण् इत्यनेन अणप्रत्यय एव भवति इत्युच्यते। सम्यक्। नाम यत्र कर्मणः कृते वयं किमपि वेतनादिकं न स्वीकुर्मः अथवा वेतनदानादिप्रसङ्गः यत्र न भवति इति भावः। इति एतावानेव विशेषः एतत् सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रं पठामः। सूत्रं दृश्यते मूले, न शब्दश्लोक व्याख्यायां दृश्यते। मूले पश्यामः चेत् न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु इत्येवं रीत्या सूत्रं वर्तते। तत्र न इति अव्ययपदं भवति। शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु इति द्वितीयं सूत्रं द्वितीयं पदं सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र शब्दश्लोककलह गाथा वैरचाटुसूत्रमन्त्रपद येषां नवानां द्वन्द्वः इति कथयति व्याख्याता। द्वन्द्वः अपि कः इति चेत् इतरेतरयोगद्वन्द्वः प्रकृते भवति। समीचीनं। ततः अग्रे सूत्रस्य अर्थः द्रष्टव्यः। एषु क्रियष्टो न, नाम एषु उपपदेषु सप्तसु कृधातोः टप् प्रत्ययः न भवति इति भावः। अपि तु कर्मण्यण इति अणैव भवति इति भावः। निषेधः अस्ति अयं। प्रकृते क्रियो हेतुताच्छील्यानुगमेषु इत्यस्य सम्बन्धः भवति, अनुवर्तनं भवति। चरेष्टः इत्यतः टः, कर्मण्यण इत्यतः कर्मणि, सुपिस्थः इत्यतः सुपि धातोः प्रत्ययः परश्च, एते च अत्र अधिकाराः सम्बध्यन्ते। अग्रे कथयति हेत्वादिषु प्राप्तः प्रतिषिध्यते। व्याख्याता कथयन्नस्ति खलु, हेत्वादिषु बोधयति च पङ्क्तिं कथयति क्रियो हेतुताच्छील्यानुलोम्येषु इति प्राप्तः टप् प्रत्ययः अनेन प्रतिषिध्यते। नाम तस्य टप् प्रत्ययस्य अनेन निषेधः क्रियते इत्यर्थः। अतः तत्र उदाह्रियते शब्दकार इति। शब्दं करोति शब्दकारः, एवमेव अन्यानि उदाहरणानि एवमेव भवन्ति। तत्र विशेषः नास्ति इति कृत्वा तानि न लिखितानि।
वयं वदामः श्लोकशब्दः अग्रिमः अस्ति श्लोकं करोति इति श्लोककारः कलहं करोति इति कलहकारः गाथां करोति इति गाथाकारः वैरं करोति इति वैरकारः चाटुं करोति इति चाटुकारः सूत्रं करोति इति सूत्रकारः मन्त्रं करोति इति मन्त्रकारः पदं करोति इति पदकारः इति एवं रूपाणि अत्र भवन्ति। नवरूपाणि आहत्य अत्र अणप्रत्ययान्तानि सिद्ध्यन्ति। नाम टप् प्रत्ययः निषिध्यते, अतः अणः अवसरः भवति इति भावः। अग्रे कथयति व्याख्याता स्तम्भशकृतोरिन् इति मूले अपि व्याख्यायामपि सूत्रमस्ति स्तम्भशकृतोरिन् इति। तत्र प्रकृते अत्र किञ्चन वार्तिकम् आरम्भे एव पठ्यमानम् अस्ति, परन्तु ततः पूर्वं वयं सूत्रस्य अर्थं पश्यामः। स्तम्भशकृतोः इन् इति पदद्वयं सूत्रे वर्तते। स्तम्भशकृतोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। तत्र स्तम्भश्च सकृत् च स्तम्भशकृतौ तयोः स्तम्भशकृतोः इति इतरेतरयोगद्वन्द्वसमासः भवति। सप्तमी अस्ति इति कृत्वा प्रकृते तस्मिन् इति निर्दिष्टे पूर्वस्य इति अर्थः तु गृहीतुं न शक्यते, यतः धात्वधिकारे उपपदप्रसङ्गः अयं। तत्रोपपदं सप्तमीस्थम् इति सुष्ठु अस्माभिः पठितं वर्तते। अतः प्रकृते स्तम्भ इति उपपदे सति शकृत् इति उपपदे च सति तत्र कर्मण्युपपदे नाम तद् कर्मभूतम् उपपदं भवेत्। कृ धातोः इन् इति प्रत्ययः भवति इति सूत्रस्य अर्थः ज्ञातव्यः। अपि च हेतुताच्छील्यानुलोम्यार्थाः ये अस्माभिः क्रियोः हेतुताच्छील्यानुलोमेषु इत्यत्र पठिताः, तेषामपि अत्र सम्बन्धः द्रष्टव्यः। अत्र आरम्भे एव वार्तिकमुच्यमानम् अस्ति व्रीहिवत्सयोरिति वक्तव्यम्, एवं खलु। नाम स्तम्भ उपपदे सति कृधातोः इनि किञ्च शकृत् इति उपपदे सति कृञधातोः इनि तत्र यथासङ्ख्यं व्रीह्यर्थः वत्सार्थश्च गम्यमानः भवेत् इति वार्तिकस्य अभिप्रायः। व्रीहिः नाम धान्यविशेषः इति ज्ञायते। अपि च वत्सः इत्येतस्यापि शावकविशेषः इति अर्थः अस्माभिः ज्ञायते एव। तत्र व्याख्याता एतद् वार्तिकविषये किं कथयन्नस्ति इत्यपि अस्माभिः द्रष्टव्यम्। कथयति स्तम्भे शकृति च कर्मण्युपपदे क्रियः इन् स्यात् नकारः इत् इति। नाम इन् इत्यत्र नकारः इति संज्ञकः भवति इति भावः। व्रीहिवत्सयोरिति इत्यत्र व्याख्याता कथयति व्रीहौ वत्से च कर्तरीत्यर्थः। स्तम्भशकृतयोः यथासङ्ख्यम् अन्वयः नाम यथासङ्ख्यमनुदेशः समानाम् इत्येतस्य प्रकृते उपस्थितिः भवति इति उदाह्रियते। स्तम्भकरिर्व्रीहिरिति तत्र पश्यन्तु, स्तम्भकरिः व्रीहिः। स्तम्भकरिः इति विशेषणं भवति व्रीहिः इत्येतस्य। तर्हि प्रकृते स्तम्भं करोति इति विग्रहे सति स्तम्भ इति कर्मण्युपपदे कृधातोः प्रकृतसूत्रेण इन् इति प्रत्ययः भवति। इनः इ अवशिष्यते। स्तम्भ कृ इ
सार्वधातुकार्धातुकयोः इत्यनेन धातोः गुणः स च रपरसन् प्रवर्तते। स्तम्भकार इ स्तम्भकरि ततः विभक्तिकार्ये कृते स्तम्भकरिः इति उदाहरणं सिद्धं भवति। व्रीहिविशेषः तस्य व्रीहिविशेषस्य नाम इदं भवति। स्तम्भ नाम तृणविशेषः इति पूर्वमपि अस्माभिः पठितं स्तम्भे नमः इति उदाहरणसाधनवेलायां। तादृश तृणाधिक्यसंवलितः व्रीहिविशेषः स्तम्भकरिः इत्युच्यते। क्षेत्रेषु वयं द्रष्टुं शक्नुमः तादृशं व्रीहिविशेषम्। इदानीं अपरम् उदाहरणं स्तम्भकरि इत्येतस्य विषये व्याख्याता किमपि कथयति वा? स्तम्भं तृणनिचयं, निचयः नाम समूहः, तृणसमूहं करोति इति विग्रहः तत्र ज्ञातव्यः इति कथयति व्याख्याता। अग्रिम उदाहरणविषये व्याख्याता किमपि न कथयति, तद् अस्माभिः स्वयमेव द्रष्टव्यं। शकृत् करिर्वत्सः इति। शकृत् नाम गोमयम् अथवा मलविशेषः। शकृतं करोति अथवा शकृत् करोति, तत्र शकृत् इति द्रष्टव्यम्, अव्ययम् अस्ति वा इति। यदि नपुंसकलिङ्गे तर्हि तु द्वितीया विभक्तेः एकवचने अपि शकृत् इत्येव भविष्यति। अतः शकृत् करोति इति विग्रहे शकृत् इति उपपदे तत्र अणि प्राप्ते अणः अपवादः टप् प्रत्ययः क्रियोहेतुताच्छील्यानुलोमेषु इति प्राप्तः, तमपि प्रबाध्य प्रकृते इन् प्रत्ययः प्रवर्तते। शकृत् कृ इन् गुणादिगं पूर्ववद् भवति। शकृत् करि इति प्रातिपदिकं सिद्धं भवति, ततः विभक्तिकार्ये कृते शकृत् करिः वत्सः इति उदाहरणं तत्र लभ्यते। दलकृत्यं प्रस्तौति। व्रीहिवत्सयोः इति किं? तत्रापि वार्तिकगतं दलं परिष्करोति। व्रीहिवत्सयोः किं? स्तम्भकारः, शकृतकारः। प्रकृते स्तम्भकारः इत्यत्र व्रीह्यर्थः नास्ति। स्तम्भं करोति इति स्तम्भकारः तृणविशेषं करोति इति अर्थः। तृणविशेषस्य सन्निवेशः वा अथवा तस्य क्वचित् आनीय व्यवस्थाप्य स्थापनं वा एतादृशं कार्यं करोति यः सः स्तम्भकारः इति भवति। तत्र कर्मण्यण इति अणैव रूपसिद्धिः भवति। उपधः वृद्ध्यादिकञ्च वयं जानीमः एव। एवमेव शकृत् करोति इति शकृतकारः, अत्र वत्सार्थः नास्ति इति कृत्वा इन् प्रत्ययोपि न भवति, अणप्रत्ययः एव भवति इति विशेषः। समीचीनम्। व्याख्यायामपि एतावानेव विशेषः एतत् सूत्रगतः वर्तते। अग्रिमं सूत्रम् अधुना वयम् अत्र पठामः। मूले व्याख्यायां तु हरतेर्धृतिनाथयोः इत्येव उक्तं। मूलं यदि पश्यामः तत्र सूत्रं दृश्यते। हरतेर्धृतिनाथयोः पशौ इति अस्ति। प्रकृते हरतेः इति पञ्चम्यन्तं पदं भवति। स्तिपानिर्देशः ह्रियहरणे धातोः कृतः वर्तते। ततः धृतिनाथयोः इति सप्तम्यन्तं पदं भवति। पशौ इत्यपि सप्तम्यन्तं पदं भवति। धृतिनाथयोः इत्यत्र इतरेतरयोगद्वन्द्वः भवति। धृतिश्च नाथश्च, धृतिनाथौ तयोः, धृतिनाथयोः, एवम् इतरेतरयोगद्वन्द्वेन अत्र विगृह्यते। प्रकृते हेतुताच्छील्यानुलोम्येषु इत्येतस्य सम्बन्धः भवति। किञ्च कर्मण्यण इत्यतः कर्मणि सुपिस्थः इत्यतः सुपि धातोः प्रत्ययः परश्च एते अधिकाराः च यथा पूर्वमत्र लभ्यन्ते। व्याख्याता अग्रे कथयति। व्याख्याता आमाम् अनयोः अर्थं कथयन् अस्ति। धृतिः इत्यस्य कः अर्थः इति चेत्
कथयति व्याख्यायां धृतिः चर्मभस्त्रिका चर्मणा निर्मितः स्यूतविशेषः धृतिः इत्युच्यते। धृतिहारः श्वा इति वृत्तिः न वृत्तौ तथा उक्तं वर्तते इति भावः। सूत्रार्थं पश्यामः। धृतिनाथयोः उपपदयोः हृयः नाम हृय इति धातोः इन् स्यात् पशौ कर्तरि नाम इन् इति प्रत्ययः भवति पश्वर्थे कर्तरि गम्यमाने इति सूत्रस्य अर्थः। प्रकृते उदाहरणानि वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठे अस्माभिः अस्य सूत्रस्य अर्थः ज्ञातः वर्तते। तावदेव अत्रैव अद्यतनपाठः उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः नवमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।